श्रीगुरुभ्यो नमः हरिः ओ अग्ना विष्णो सजोषसा अग्ना विष्णो इत्यग् विष्णु सजोषसेमाः सजोषसेति स जोषसा इमा वर्धन्तु वर्धन्तु वा गिरः गिर इति गिरः युम्नैर्वाजेभिः वाजेभिरा वाजे आगतम् गतमिति गतम् वाजश्च चमे मे प्रसवः प्रसवश्च प्रसव इति प्रसवः चमे मे प्रयतिः प्रयतिश्च प्रयति प्र यतिः चमे मे प्रसीतिः प्रसितिश्च प्रसिति प्रासितिः चमे मे धीतिः धीतिश्च चमे मे क्रतुः क्रतुश्च चमे मे स्वरः स्वरश्च मे श्लोकः श्लोकश्च चमे मे श्रावः श्रावश्च मे मे श्रुतिः श्रुतिश्च चमे मे मे ज्योतिः ज्योतिश्च चमे मे मे शुवः शुवश्च चमे मे प्राणः प्राणश्च प्राण इति प्र अनः चमे मे पानः अपानश्च अपान इत्यप अनः चमे मे व्यानः व्यानश्च व्यान इति वि अनः चमे मे सोः असुश्च चमे मे चित्तम् चित्तम् च समे म आधीतम आधीतम् आधीतं च आधीतमित्याधीतम् चमे वाक् वाच चमे मे मनः मनश्च चमे मे चक्षुः चक्षुश्च समे मे श्रोत्रम् श्रोतं च समे मे दक्षः दक्षश्च समे मे बलम् बलं च समे म ओजः ओजश्च समे मे सहः सहश्च समे म आयुः आयुश्च समे मे जरा जरा च समे म आत्मा आत्मा च समे मे तनोः तरोश्च चमे, ए, में तनुह, चमे ए, में शर्म शर्म च समे मे वर्म वर्म च चमे ए, में अङ्गानि च समे मे स्थानि अस्थानि च समे मे परोगंसि परोगंसि च समे मे शरीराणि शरीराणि च समे म इति मे हरिः ओ ॐ शां तिश्याम् शान्तिः